श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम अधिकार परिग्रह पत्तदिः षष्ठी। प्राप्याधिकारमुचितं भुवनस्य गुप्तै भद्रासनं भरतवन्दितम् आश्रयन्त्या मध्येऽवतीर्णमिव माधव पादरक्षे मातस्त्वयापि मनुवंश महीपतीनाम् राजासने रघुकुलोद्वह पादरक्षे नीराजनं समभवत् समयोचितं ते श्लाघावशेन बहुशः परिगूर्णिताभिः सामन्तमौलिमणिमङ्गलदीपिकाभिः पृथ्वीपतीनां युगपत्किरीटाः प्रत्यर्थिनां राणितुम् अर्तिनां च प्रापुस्तदा राघव पादरक्षे त्वदीयमास्थानिक पादपीठम् प्रणम्य रङ्गेश्वर पादरक्षे दूरोपनीतै उपदा विशेषैः सभाजयन्ति स्म तदा सभायाम् उच्चैस्तरामुत्तरकोसलास्त्वाम् अपावृतद्वारम् अयन्त्रिताश्वम् रङ्गेश पादावनि पूर्वमासीत् त्वया यदृच्छा सुखसुप्तपान्तम् रामे वनस्तेऽपि पदं रघूनाम् अनन्य भक्तिर्मणिपादुके त्वाम् अभ्यर्चयन् दाशरथिर्द्वितीयः विकल्प्यमानः प्रथमेन कीर्त्या वन्द्यस्वयं व्योम सदां बभूव अरण्ययोग्यं पदमस्पृशन्ति रामस्य राजार्हपदे निविष्टा आस्थाननित्या सिकया निरास्तः स्वर्गौकसां स्वैरगतेर्विघातम् राजासने चेत् भवती निषन्ना रङ्गेश पादावनि तन्न चित्रम् यत्राधिरूढा क्रमशः पुरा त्वाम् उत्तंसयन्ते रघुसार्वभौमाः भद्रासनं चेत् परिवृत्तमासीत् देवीशनं दक्षिणतो मुखं ते कथं भवेत् काञ्चन पादरक्षे रामस्य रक्षो मृगया विहारः यावत् त्वया राघव पादरक्षे जिगीषता राक्षसराजधानी मालेवता वल्लुलिता मदान्तैः उद्यानशाखा मृगयूतपैस्ते महीक्षतां राघव पादरक्षे भद्रासनस्तां भवतीं स्पृशन्तः पूर्वं तदा त्वे नियतेऽपि भूयः कल्याणतामानशिरे किरीटाः अनिच्छत पाण्डरमातपत्रं पित्रा वितीर्णं मणिपादरक्षे आसीत् त्वदर्थं विधृतेन तेन छाया समग्रा भरतस्य मौलौ पादुके रघुपतौ यदृच्छया प्रस्थिते वनविहार कौतुकात् आदिराज्यमधिगम्य ते युवाम् अक्षतं वसुमतीम् अरक्षतम् रघुवीर पदानुषङ्गमात्रात् परिबर्हेषु विनिवेशिता यदि त्वम् अधिकारदिने कथं पुनस्ते परिवारास्तव पादुके बभूवुः पुरुषार्थ चतुष्टयार्थिनीनां परिषत्ते महिता वसिष्ठ मुख्यैः क्रय विक्रय पट्टनं प्रजानाम् अभवत् काञ्चन पादुके तदानीं मनुजत्वतिरोहितेन शक्ये वपुषैकेन विरोधिनां निरासे अभद्र
व्रजद्वरदादिभेदमीशः स्वयमाराधयितुं पदावनि त्वाम् मगधाङ्गकलिङ्गवङ्गमुख्यान् विमतान् रन्ध्र गवेषिणः ससैन्यान् रघुपुङ्गव पादुके विजिज्ञे वरदशासनम् उद्वहन् भवत्याः अनितरवहनीयम् मन्त्रिमुख्यैर्यदात्तत् त्वयि विनिहितमासीत् सूर्यवंशादिराज्यम् रघुपतिपदरक्षे रत्नपीठे तदानीम् श्रियमिव ददृशुस्त्वाम् सादरम् लोकपालाः परिहृतदण्डकात्व गमनम् पदरक्षिणी तत् परिणत विश्वसम्पदुदयम् युवयोर्द्वितयम् रघुपतिरत्नपीठमधिरुह्य तदा विदते व्यपगत वैरिभूपनिलयम् वसुधावलयम् प्राप्तोदया तदानीम् किमपि तमस्तन्निराकरोद्भवती तनुरिव मनुकुलजनुषा प्रसवित्री रत्नपादुके सवितुः प्राप्तोदया तदानीम् किमपि तमस्सन्निराकरोद्भवती तनुरिव मनुकुलजनुषा प्रसवित्री रत्नपादुके सवितुः इति श्री पादुका सहस्रे अधिकार परिग्रह पद्धतिः षष्टि।